ಸಂಸ್ಕೃತದಲ್ಲಿ ಮತ್ತೆ ಒಂದು ಬನ್ನಂಜೆ ಬಗ್ಗೆ ಒಂದು ಭಾಷಣವನ್ನು ಇಲ್ದಿರ ಈ ಪ್ರೋಗ್ರಾಮ್ ಮುಗಿಸೋಕ್ಕಂತೂ ಸಾಧ್ಯ ಇಲ್ಲ. ಅದನ್ನು ಮಾತಾಡಲಿಕ್ಕೆ ಬರ್ತಾ ಇದ್ದಾರೆ ಶ್ರೀ ಗುರುರಾಜ್ ನಾಯಕ್ ಅವರು. नमो नमः. भगवन्तं श्रीकृष्णं प्रणम्य अत्र उपस्थितान् अभ्यागतान् गण्यान् गुरुजनान् प्रणम्य कानिचन स्मरणानि आचार्यविषये गोविन्दाचार्यस्य विषये कानिचन स्मरणानि अत्र निरूपयितुम् इच्छामि. मम बन्नञ्जे गोविन्दाचार्यस्य प्रवचनश्रवणं बाल्ये एव अभवत्, परन्तु मुखतः तस्य वार्तालापं तेन सह वार्तालापं सानोजे नगरे अभवत्. प्रायशः एषः 14 वा 15-20-तमे वर्षे 2014 वा 15 अस्मिन् वर्षे अहं तत्र सानोजे नगरे आसम्. संशोधकः आसन्, पोस्ट डॉक्टरल स्कॉलर इति कार्यं तत्र कुर्वन् आसन्. तदा गोविन्दाचार्यः मठे सानोजे नगरस्य मठे कठोपनिषदः प्रवचनम् अकरोत्. तस्मिन् सन्दर्भे तत्र कठोपनिषत् सर्वे जानन्ति. तत्र नचिकेतसः विचारः कथं तस्य सः आत्मविद्यायाः संग्रहं करोति, मृत्युं कथं सः संवादः करोति मृत्युना सह, तत्सर्वमपि जायते. प्रवचनं श्रुतवान् अहं गोविन्दाचार्य सम्मुखे स्थित्वा श्रुतवान्. तस्य भावः सर्वे जानन्ति. प्राचीनम् अर्वाचीनं तस्य भेदः नास्ति. द्वयोः संयुज्य सुवर्णमध्यममार्गः इति यः भगवान् बुद्धः वदति तथा एव तस्यापि ऋषि प्रायः एव. अतः तादृश एव निरूपितवान्. तस्य प्रवचनानन्तरम् आचार्यं गत्वा उक्तवान्, आचार्यः अहं संशोधकः अस्मि, विज्ञानविषये अत्यधिक उत्साहः अस्ति. इदानीम् एकः प्रश्नः अस्ति. विज्ञानं सर्वे जानन्ति, सैन्स्, वि आल् लव् सैन्स्. मम प्रश्नः एषः अस्ति. अत्र कठोपनिषत् प्रायशः अस्माकम् उपनिषत् दशोपनिषत्सु अन्यतमः, परन्तु मम अति इष्टतमः. अतः उक्तवान् अत्र कठोपनिषदि अस्ति एषः विचारः कथम् आत्मविद्यां सम्पादितव्यम् इति. सः वैज्ञानिकी अस्ति, सैन्टिफिक् अप्रोच् अस्ति. किमपि तत्र अन्यं न निरूपितवान् एव किल. एव्रिथिङ्ग् इस् पर्फेक्ट्लि सैन्टिफिक् द अप्रोचस्. यदि एषा परम्परा अस्माकं भारतीयानाम् आसीत् तर्हि कथं रिनैसेन्स् इति विज्ञानस्य पुनरुत्थानं कथं पाश्चात्यदेशे अभवत्, न तु भारतदेशे. प्रश्नः, how did we lose that renaissance of science to West? Why did we not have it in Bharat? What was the missing element? एषः एकः प्रश्नः. आचार्यः बहु सम्यक् उक्तवान्. क्षणानन्तरं सः उक्तवान्, पश्यतु यत्र विज्ञानपरम्परा अस्ति किल, परम्परा अर्थः कः, तस्य प्रयोगः भवतु. Somebody has to use it, परम्परा, keep it alive. अतः पश्यतु सा वाहिनी अस्ति, वाहिनी, फ्लोयिंग रिवर. वाहिनी तर्हि तत्र नवजलम् आगच्छति, आगतजलं निर्गच्छति, सर्वदा एवमेव भवति. तथैव परम्परायामपि नूतनविचाराः, नूतनचिन्तनम् आगन्तव्यं. पुरातनं तत्र गच्छति, तत्र संयोगः भवति. अतः परम्परा अपि एवमेव भवतु. किं भवति चेत् यदा कदा शुष्का भवति एषा वाहिनी, स्थगिता जायते, सरांसि जायते, स्माल् लेक्स् फार्म्, पाण्ड्स् फार्म्, when it starts to get dried up. तदा एव मलस्य
अधिकता भवति. That is when it starts smelling, bad things happen. अतः परंपरा, it is our duty to actually keep this parampara alive. परंपरायाः एतस्य प्रबोधनार्थं वयं सर्वे कार्यं कुर्वन्तु, वयं अस्माभिः करणीयः इति आचार्यः उक्तवान्. प्रथमप्रश्नस्य ನಿಂತ ನೀರು ಆಗಬಾರ್ದು, ಅವರದೇ ಮಾತಿದು, ನಿಂತ ನೀರು ಆಗಬಾರ್ದು ಪರಂಪರೆ. तदनन्तरम् अहम् अन्यम् एकं प्रश्नं पृष्टवान्. यदि परम्परा एषा अस्ति, वयम् इदानीम् अत्रत्य अमेरिकादेशे स्मः, अत्र वैज्ञानिकविषयाः भवन्ति. इदानीं बहु सम्यक् वयं कथम् एषः विश्वः चलति, तस्य कार्यशैली का इति वयं सर्वे संशोधनरूपेण सर्वमपि चिन्तयन्तः स्मः. कथम् एतस्य ज्ञानबोधनं न भवति भारतीयविद्यापीठे. अत्र विद्यापीठ गुरुकुलाः सन्ति किल, गुरुकुले शिष्याः they learn something. Why don't they learn science, आधुनिकविज्ञानं? The same way, why did we not learn the Vaidika parampara in our schools, the so-called Paschatya westernized schools learning? How can we build this? एतस्य संयोगः वा सामीप्यं कथं साध्यं भवति वा न वा? सर्वे अस्मासु इदानीम् अमेरिकादेशे वयं स्मः, अस्माकं बालाः अत्र पठन्ति. कथं वयं दातुं शक्नुमः एतस्य संयोगः तेषां? This is a challenge even now for us, for our kids. How are we going to make the two ends meet? आचार्यः, अतः एव अहं चिन्तयामि, धनञ्जय गोविन्दाचार्यः ऋषिः एव इति. The answer he gave is beautiful. He said, आचार्यः वदति, यदि विज्ञानम् अस्ति, विज्ञानम् अस्माकं भारते भारतीयसंस्कृत्यां भारतीयवातावरणे जातं, तर्हि अस्माकम् अस्ति. परम्परा ज्ञानस्य स्वामी कोऽपि नास्ति, ज्ञानं सर्वेषां भवति, परन्तु परम्परा वा तस्य प्रयोगः यदि भारतदेशे भूता, भारतवातावरणे सम्भूता, तर्हि अस्माकं भवति. वयं सर्वे, we can all accept it. It gets into our, just the way Ramayana, Mahabharata. We don't have to learn anything. They just come automatically. The same way, Vijnanam api bhavati yadi it is internalized. Parantu yadi tad na kritam, anyataha, when we get it from somewhere, neetva atra we start to put it in, insert it as a foreign element. Tada eva कष्टः भवति. इदानीम् अस्माकं परिस्थितिः एवमेव अस्ति. It has been introduced to our Bharatiya education system as a separate, as an alien form, in the form that was good for Western civilization, but not for how our upbringing is. अस्माकं वैदिकपरम्परायां तं संयुज्य दातव्यम् आसीत्, परन्तु न कृतम्. अतः विज्ञानविषयः अन्यत्र एकत्र अस्ति, पृथक् अस्ति, अन्यत्र अस्ति अस्माकं वैदिकविषयः. द्वयोः संयोगः न अभूत् पूर्वम्. अतः आचार्यः उक्तवान्, सः एषः ब्राह्मस्य, यः ब्राह्मम् इच्छति, इंटेलेक्चुअल् इति वदति, तस्य मुख्यविचारः एषः. कथं एतयोः संयोगः भवतु, तदनन्तरं तस्य कृते किं कर्तव्यं, what do we have to do as being part of this process? If we want to keep that parampara alive and take it to the next generation, how do we do this together? एषः धनञ्जय गोविन्दाचार्यस्य स्मरणानि एतानि कानि. एतस्यानन्तरं किञ्चित् एकमेव द्वयोः वाक्यद्वयम् उक्त्वा अत्र समारोपं करोमि. गोविन्दाचार्यः इदानीं सर्वे श्रुतवन्तः गायनम्, अनन्तरम् अत्र भाषणमपि श्रुतवन्तः किल. सः इदानीम् अत्र अस्ति किल. He is with us, right? Do you all agree? आम्, उत्तमम्. इतोपि
उच्चैः आम् आचार्यः अस्मासु अस्ति सः किमर्थं कालिदासः अपि उक्तवान् ज्ञानदेहस्य अन्तः एव न भवति सर्वदा स जीवति एव अतः आचार्यः अत्र अस्ति अस्मासु अस्ति अस्माकं स्मरणेषु अस्ति चिन्तनेषु अस्ति सः इदानीं तं वयम् अग्रिम अस्माकं बालानां वा ये आगच्छन्ति युवजनाः तां वयं दातुं सर्वे शक्ताः भवेयुः इति आचार्यः उक्तवान् तस्य एतस्य भाषणस्य वा कार्यक्रमस्य प्रथमतया पूर्णप्रसाद महोदयः उक्तवान् सप्त इति ह्यूस्टन् इति लेटर्स् मध्ये सप्त अक्षराणि सन्ति इति सप्त एव उपयुज्य अन्यम् एकम् उदाहरणं ददामि महोदयः सः उक्तवान् सप्तवर्णानि सप्तधातवः इति अन्यमस्ति सप्तसन्तानम् इति सप्तसन्तानानि वा सप्तसन्ततयः इति संस्कृत अस्माकं पराशरस्मृत्यो अपि भवति सप्तसन्तत्यः इति 7 types of santati. Santati is anything that comes of offsprings. 7 types. There are 7 types, sapta santatayah. And the first one we all know, sapta biological offspring, putraha, putri, sarve jananti. So that is first level of impact. अस्माकं प्रभावः पुत्रः पुत्री अपत्येषु भवति सः प्रथमस्तरः द्वितीयस्तरः दानरूपेण we can donate something for a cause and then make something happen दानरूपेण भवति द्वितीयः स्तरः अनन्तरं निर्माणं किमपि मन्दिरनिर्माणं वा किमपि सत्रस्य यागसत्रं किमपि भवति तस्य कृते किमपि दातुं वा दत्त्वा निर्माणं कृत्वा निर्मापयित्वा वयं प्रभावं कर्तुं शक्नुमः वापि कूप तटाकानां निर्माणं वा निर्मापणं तदपि अन्यः अनन्तरं किं भवति ग्रन्थरचना काव्यरचना सः प्रभावः जायते ततः अनन्तरम् अस्ति विद्यादानम् अस्मासु यत्किं विद्या या का विद्या अस्ति तां दानं कृत्वा शिष्यान् वयं सृष्टीकुर्मः सः षष्ठः अस्ति सप्तमः किमस्ति एतत् सर्वमपि अतीत्य संस्थाः राज्यानि institution coming up with new institutions building them up antimah prabhavah the 7 forms of santatayah the last one which is encompassing all of that goes beyond this is what rishi jana kuruvanti the rishi parampara that we all celebrate that exactly goes beyond this and takes the 8th step antimah padah asti saha asti to create a movement jagriti jana manasi परिणामं कृत्वा अस्मासु किञ्चित् यदि परिवर्तनं भवति चेत् तर्हि तस्य प्रभावः जातः तस्मिन् तेषु जनेषु तेषां मनसि एषः ऋषिः सर्वदा जीवति तादृशस्वरूपः अर्वाचीन अस्माकं कालीनः वयं सर्वे दृष्टवन्तः स्पृष्टवन्तः श्रुतवन्तः तादृश व्यक्तिः अस्ति वन्नञ्जे गोविन्दाचार्यः वयमेव भाग्यशालिनः धन्यवादः वन्दनानि